श्री आनन्दसागरस्तवम्। विज्ञापनार्हविरलावसरानवाप्त्या मन्दोद्यमे मयि दवीयसि विश्वमातुः अव्याजभूतकरुणापवनापविद्धानि अन्तस्मराम्यहमपाङ्गतरङ्गितानि। आवेद्यतामविदितं किमथाप्यनुक्तं वक्तव्यमान्तररुजोपशमायनालम् इत्यर्थ्यसे किमपि तच्छ्रवणे निधातुम् मातः प्रसीद मलयध्वज पाण्ड्यकन्ये। आक्रन्दितं रुदितमाहतमानने वा कस्यार्द्रमस्तु हृदयं किमतः फलं वा यस्या मनोद्रवति या जगतां स्वतन्त्रा तस्यास्तवाम्ब पुरतः कथयामि खेदम्। पर्याकुले मनसि वाचि परिस्खलन्त्याम् आवर्तगर्त इव चक्षुषि घूर्णमाने कस्तेऽभिदास्यति शिवे ममतामवस्थाम् काले दयस्व कथयामि तवाधुनैव। भक्तिं करोतु नितरां सुरजातिमात्रे ग्रामीण जन्तुरिव पौरजनेषु लोकः अन्यत्र देवि भवदीय पदारविन्दात् आकृष्यमाणमपि मे हृदयं न याति। अङ्गीकुरु त्वमवधीरय वा वयं तु दासास्तवेति वचसैव जयेम लोकान् एतावतैव सुकरो ननु विश्वमातः उद्दण्डदण्डधर किङ्करमौलिभङ्गः। वेदान्तवाक्यजनितं विमलं विचारैः आसाद्य बोधमनुचिन्तनतोपरोक्षम् मुक्तिं व्रजन्ति मनुजा इति सूक्तिमाद्याम् आलम्ब्य कस्तरितुमर्हति शैलकन्ये। एकैकवेदविषयाः कति नाम शाखाः तासां शिरांसि कति नाम पृथग्विधानि अर्थावबोधविधुरोऽक्षरलाभ एव केषां नृणां कतिभिरस्तु शरीरबन्धैः। न्यायाः परस्परविभिन्नदिशः सहस्रम् उच्चावचानि च भवन्त्युपबृंहणानि एवं स्थिते गिरिसुते निगमोपलानां तात्पर्यसारमवधारयितुं क्षमः कः। अस्त्वक्षरग्रहविधिर्जनुषां सहस्रैः आपाततो भवतु नाम ततोऽर्थबोधः दुर्वादिकल्पितविकल्पतरङ्गसान्द्रान् दुष्पूर्वपक्षजलधीन् कथमुत्तरेयुः। ब्रह्मेति शक्तिरिति बन्धविमोचनीति मायामयीति मदनान्तकवल्लभेति सप्ताष्टशब्दपरिवर्तनमात्र एव सामर्थ्यमावहति शास्त्रपरिश्रमोऽयम्। तस्मै प्रसीदसि गिरीन्द्रसुते य इत्थं सम्पादयेत शनकैरपरोक्षबोधम् यस्मै प्रसीदसि स च क्षमतेव बोद्धुम् इत्थं परस्परसमाश्रयमेतदास्ते। आकर्णय त्वमिममभ्युपगम्य वादं जानातु कोऽपि यदि वा हृदयं श्रुतीनां तस्याप्यसङ्ख्य भवबन्धशतार्जितोऽयं द्वैतभ्रमो गलतु जन्मशतैः कियद्भिः। काले महत्यनवधावपतन् कदापि क्वाप्यन्तिमे जनुषि कोऽपि गतिं लभेत इत्थं समर्थनविधिः परमागमानां पर्यायसूक्तिविधया नयनं नञर्थे। एकापवर्गसमये जगतोपवर्गः। सर्वापवर्गसमये पुनरस्तशङ्कः ईदृग्विधं कमपि पक्षमिहावलम्ब्य स्थातुं सुखक्षममनेन पथा प्रवृत्तैः। अभ्यस्य वेदमवधार्य च पूर्वतन्त्रम् आलक्ष्य शिष्टचरितानि पृथक्विधानि अध्यापनादिभिरवाप्य धनं च भूरि कर्माणि मातरलसाः कथमाचरेयुः। आयस्य तावदपि कर्म करोतु कश्चित् तेनापि मातरधिकं किमिवानुभाव्यम्। आस्ते सुखं य इह भारतवर्षसीमनि आस्ते स किञ्चिदित उत्तरतोपसृत्य। कर्म त्यजेम यदि नूनमधः पतेम यद्याचरेम न कदापि भवं तरेम। कर्म त्यजेदिति चरेदिति च प्रवृत्ताः भावेन केन निगमा इति न प्रतीमः। कर्मण्यकर्मविधिरेष यदाचरन्ति कर्माणि तत्तदनुबन्धजिहासयेति सत्यं तथाप्यभिनवो भविता न बन्धः प्राचीनबन्धहरणे क इवाभ्युपायः। प्रारब्धकर्म कियदारभते कियद्वा प्रारप्स्यते कियदिदं क इवावधत्ताम्। कालः कियानिव मया प्रतिपालनीयः यस्य क्षणार्धमपि कल्पशतत्वमेति। पुंसः क्षणार्धमपि संसरणाक्षमस्य साङ्ख्यादयः सरणयो न विशन्ति कर्णम्। सङ्ख्याय गाङ्गसि कथा सकलाश्च सूक्ष्मा भुङ्क्ष्वेति वागिव महाक्षुधयार्दितस्य। भक्तिस्तु का यदि भवेत् रतिभावभेदः तत्केवलान्वयितया विफलैव भक्तिः। प्रीतिस्त्वयि त्रिजगदात्मनि कस्य नास्ति स्वात्मद्रुहो न खलु सन्ति जनास्त्रिलोक्याम्। आत्मा समस्तजगतां भवतीति सम्यक् विज्ञाय यद्वितनुते त्वयि भावबन्धम् सा भक्तिरित्यभिमतं यदि सिद्धमिष्टं व्यर्थं विशेष्यमलमस्तु विशेषणं नः। स्वात्मेतरत्वमवधार्य परत्वबुद्ध्या यत्प्रीयते गुरुजनेष्विव सैव भक्तिः। स्यादेतदेवमियमेव तु मे जिहास्या द्वैतभ्रमात् किमधिकं भवबन्धमूलम्। सेवैव भक्तिरिति कर्मपथप्रवेशः सेव्यप्रसादफलका किल कर्म सेवा। ध्यानप्रवाह इति चेत् श्रवणात् तृतीयः प्रागेव मातरयमाकलितोऽभ्युपायः। अत्रैव दास्यसि विमुक्तिमथापि याचे मातः शरीरपतनं मणिकर्णिकायाम्। अस्तु स्वकृत्यमनुकम्पनमीश्वराणां दासस्य कर्म करतैव तथा स्वकृत्यम्। सद्यो भवेत् सुकृतिनामुपदेशलाभः पापात्मनां बहुतिथे समये व्यतीते। इत्यादिभिः किल पुराणवचोभिरम्ब वाराणसीमपि न याचितुमुत्सुकोऽस्मि। आक्रान्तमन्तररिभिर्मदमत्सराद्यैः गात्रं वलीपलितरोगशतानुविद्धम् धारैः सुतैश्च गृहमावृतमुत्तमर्णैः मातः कथं भवतु मे मनसः प्रसादः। धन्याः कति त्रिभुवने परमोपभाग्यं संसारमेव परमेश्वरि भावयन्तः। आभासरूपमवबोधमिमं समेत्य क्लिश्ये कियत् कियदहं त्वमुना भवेन। का संस्कृतिः किमपचारनिबन्धनेयम् कीदृग्विधस्य तव किं क्षतमेतयेति प्रश्ने तु नास्मि कुशलः प्रतिवक्तुमेव खेदस्तु मे जननि कोऽप्ययमेवमास्ते। एवं गतस्य मम साम्प्रतमेतदर्हम् अत्रेदमौपयिकमित्थमिदम् च साध्यम् अस्मिन् प्रमाणमिदमित्यपि बोद्धुमम्ब शक्तिर्न मे भुवनसाक्षिणि किं करोमि। न ज्ञायते मम हितं नितरामुपायः दीनोऽस्मि देवि समयाचरणाक्षमोऽस्मि तत्त्वामनन्यशरणः शरणं प्रपद्ये मीनाक्षि विश्वजननीं जननीं ममैव। किञ्चिन्मया श्रुतिषु किञ्चिदिवागमेषु शास्त्रेषु किञ्चिदुपदेशपथेषु किञ्चित् आघ्रातमस्ति यदतो भवतीं वरीतुम् गोप्त्रीति काचिदुदपद्यत बुद्धिरेषा। ब्रह्मैवमेवमहमेष तदाप्त्युपाय इत्यागमार्थविधुराः प्रथमे दयार्हाः त्वद्रक्षकत्वगुणमात्रविदो द्वितीया इत्यर्थये सदधिकारनिरूपणाय। मातः करोषि ममतां मयि यावदीशत् तावद्यते मम ततः किमिवास्ति साध्यम् मामित्थमित्थमुपयुङ्क्ष्व न विस्मरेति किं स्वामिनं त्वरयते क्वचन स्वभृत्यः। त्याज्यं त्यजानि विहितं च समाचराणि नित्येषु शक्तिमनुरुध्य हुवर्तितव्यम् तद्बुद्धिशक्तिमनुरुध्य न कार्यशक्तिम् इत्येतदेव तु शिवे विनिवेदयामि। आत्मैव भार इति तं त्वयि यो निधत्ते सोऽङ्गानि कानि कलयत्वलसः प्रपत्तेः विश्वस्य साक्षिणि विलक्षणलक्षणाय विस्रम्भसम्पदियमेव समस्तमङ्गम्। त्वत्प्रेरणेन मिषतः श्वसतोऽपि मातः प्रामादिकेऽपि सति कर्मणि मे न दोषः मात्रैव दत्तमशनं ग्रसतः सुतस्य को नाम वक्ष्यति शिशोरतिभुक्तिदोषम्। मुक्तिं सिषाधयिषतां निजयैव बुद्ध्या प्रारब्धकर्म भवतु प्रतिबन्धहेतुः त्वामेव साधनतयापि समाश्रितानां तुल्यं तदम्ब यदि कस्तव वीरवादः। प्रारब्धकर्म गिरिजे भवदाश्रितानाम् अन्यत्र सङ्क्रमयनाशयवासमूलम् मर्त्याश्च खल्वपि विषं वपुषि प्रसक्तम् सङ्क्रामयन्ति परतोऽपि च नाशयन्ति। त्वद्दर्शनश्रवणवन्दनचिन्तनादिषु अक्षाणि देवि विनियुज्य यथाधिकारम् रक्षेत्य भवसम्भृतयैव मैत्र्या रुन्ध्यां यदि स्थिरममोऽन्यधुनैव न स्युः। त्रातव्य एष इति चेत् करुणामयि स्यात् त्रायस्व किं सुकृतदुष्कृतचिन्तया मे कर्तुं जगत्तिरयितुं च विशृङ्खलायाः कर्मानुरोध इति कं प्रतिवञ्चनेयम्। त्वय्यर्पितं प्रथममप्पययज्वनैव स्वात्मार्पणं विदधता स्वकुलं समस्तम् का त्वं महेशि कुलदासमुपेक्षितुं मां को वानुपासितुमहं कुलदेवतां त्वाम्। मौढ्यादहं शरणयामि सुरान्तरं चेत् किं तावता स्वमपि तस्य भवामि मातः अज्ञानतः परगृहं प्रविशन् परस्य स्वत्वं प्रयास्यति पशुः किमु राजकीयः। आधाय मूर्धनिवृतैव भरं महान्तं मूर्खा निमज्जत कथं भवसागरेऽस्मिन्। विन्यस्य भारमखिलं पदयोर्जनन्या विस्रब्धमुत्तरत पल्वलतुल्यमेनम्। क्वेदं पतिष्यति वपुः क्व ततोऽनुगम्यम् को दण्डयिष्यति कियन्तमनेहसं वा। किं तस्य सन्तरणसाधनमित्यनन्ता चिन्ता स्थिता त्वयि शनैरवतारिता सा। ज्ञानं दिशेयमुत तेन विनोद्धरेयम् प्रारब्धमप्यपलपेयमुतानुरुन्ध्याम्। इत्थं सकृत्प्रपदनैकवशं वदाय मातुर्मयि प्रववृते महतीह चिन्ता। एतज्जडाजडविवेचनमेतदेव क्षित्यादितत्त्वपरिशोधनकौशलञ्च ज्ञानञ्च शैवमिदमागमकोटिलभ्यम् मातुर्यदङ्घ्रियुगले निहितो मयात्मा। षत्रिंशदावरणमध्यजुषि त्वदङ्घ्रौ हालास्य नाथ दयिते निहितो मयात्मा। भूभूतलत्रिदिववर्तिषु कः क्षमेत तच्चक्षुषापि निभृतेन निरीक्षितुं माम्। बन्धं हरिष्यसि सुखं वितरिष्यसीति निश्चप्रचं निखिलमम्ब तदास्त एव। सम्प्रत्यहं त्वयि निधाय भरं समस्तं यन्निर्वृणोमि किमितोऽपि ममापवर्गे। काश्यां निपातय वपुष्वपचालये वा स्वर्गं नय त्वमपवर्गमधोगतिं वा। अद्यैव वा कुरु दयां पुनरायतौ वा कः सम्भ्रमो मम धने धनिनः प्रमाणम्। नाहं सहे तव कथा श्रवणान्तरायम् नाहं सहे तव पदार्चन विच्युतिं वा। मोक्षं दिशैतदविरुद्धमिदं न चेत् स्यात् नैवास्तु मातरपवर्गमहोपसर्गः। आचूडमाचरणमम्ब तवानुवारम् अन्तस्मरन् भुवनमङ्गलमङ्गमङ्गम् आनन्दसागरतरङ्गपरम्पराभिः आन्दोलितो न गणयामि गतान्यहानि। पाषाणतोऽपि कठिने शिरसि श्रुतीनां प्रायः परिक्रमवशादिव पाटलाभम् अम्ब स्मरेयममृतार्णवमाथलब्ध हैयङ्गवीन सुकुमारमिदं पदं ते। ये नाम सन्ति कतिचिद् गुरवस्त्रिलोक्यां तेषामपि स्वयमुपेतवता गुरुत्वम् पादेन मोद्नि विधृतेन वयं तवाम्ब संसारसागरमिमं सुखमुत्तरामः। साधारणे स्मरजये निटिलाक्षि साध्ये भागी शिवो भजतु नाम यशः समग्रम्। वामाङ्घ्रिमात्रकलिते जननि त्वदीये का वा प्रसक्तिरपि कालजये पुरारेः। स्यात्कोमलं यदि मनो मम विश्वमातः तत्पादयोर्मृदुलयोस्तव पादुकास्तु। स्यात्कर्कशं यदि करग्रहणे पुरारेः अश्माधिरोहणविधौ भवतुपयोगः। प्रस्निग्धमुग्धरुचिपादतले भवत्या लग्नं दृढं यदिह मे हृदयारविन्दम्। एषैव साग्रभुवनद्विषतीपतित्व साम्राज्यसूचनकरी तव पद्मरेखा। अप्राकृतिं मृदुलतामविचिन्त्य किञ्चित् आलम्बितासि पदयो सुदृढं मया यत् तन्मे भवार्णवनिमज्जनकातरस्य। मातः क्षमस्व मधुरेश्वरि बालकृत्यम्। यत्राणमन् पशुपतिः प्रणयापराधे मन्दं किल स्पृशति चन्द्रकलाञ्चलेन। पुष्पार्चनेऽपि मृदितं पदयोर्युगं तत् मातस्तुदन्ति न कथं परुषा गिरो मे। अव्याजसुन्दरमणुत्तरमप्रमेयम् अप्राकृतं परममङ्गलमङ्घ्रिपद्मम् सन्दर्शयेदपि सकृद्भवती दयार्द्रा द्रष्टास्मि केन तदहं तु विलोचनेन। दिव्यादृशोऽपि दिविषद्ग्रहणोचितानि वस्तूनि काममवधारयितुं क्षमन्ते त्वन्मात्रवेद्यविभवे तव रूपधेये त्वद्भाव एव शरणं परिशेषितो नः। अस्मिन् महत्यनवधौ किल कालचक्रे धन्यास्तु ये कतिपये शुकयोगिमुख्याः लीनास्त्वदङ्घ्रियुगले परिशुद्धसत्त्वाः तानात्मनस्तव नखानवधारयामः। आशैशवान्ममतया कलितस्त्वयासौ आनृण्यमम्ब तव लब्धुमनामृगाङ्कः स्वात्मानमेव नियतं बहुधा विभज्य त्वत्पादयोर्विनिदधे नखरापदेशात्। नान्तः प्रवेशमयते किमपि श्रुतं मे नास्तिक्यवादशिलया प्रतिरुध्यमानम् तत्पातयां यहमिमां महतीमधस्तात् पादोदकेन कियता परदेवतायाः। सन्नाहिभिर्यमभटैः परिवार्यमाणे मय्यर्भके करुणया स्वयमापतन्त्याः आकर्णयेयमपि नाम विरामकाले मातस्तवाङ्घ्रिमणिनूपुरशिञ्जितानि। ब्रह्मेश केशवमुखैर्बहुभिः कुमारैः पर्यायतः परिगृहीत विमुक्तदेशम् उत्सङ्गमम्ब तव दास्यसि मे कदा त्वं मातृप्रियं किल जडं सुतमामनन्ति। ऊरौ शिरस्तव निवेश्य दयावितीर्ण संव्यानपल्लव समीर विनीतखेदम् अत्रैव जन्मनि विभो परमोपदेशम् आकर्णयेयमपि किं मणिकर्णिकायाम्। काञ्ची गुणग्रथित काञ्चन चेलदृश्य चण्डातकांशुकविभा परभागशोभी पर्यङ्कमण्डलपरिष्करणं पुरारेः ध्यायामि ते विपुलमम्बनितम्बबिम्बम्। गर्भे निवेश्य भुवनानि चतुर्दशापि संरक्षितुं कलितनिश्चितया भवत्या प्राकारमेव रचितं परितोऽपि नूनम् ऊहे सुवर्णमयमेदुरपट्टबन्धम्। मुक्ताश्च खल्वपि यदि त्रिपुरे भवत्याः स्तन्याशयास्तनतटं न परित्यजन्ति अस्माकमुद्भटभव ज्वरतापितानाम् आर्द्रीभवन्तु वदनानि कुतो न हेतोः। नष्टोपलब्धमधिगत्य शिशुञ्चिरान्मां वात्सल्यविधृतहृदः परदेवतायाः क्लिद्यत्पयोधरविनिःसृतदुग्धबिन्दु निष्यन्द पङ्क्तिरिव दीव्यतिहारयष्टिः। यत्तद्धनुर्जनमनोमयमैक्षवं ते तस्यास्तु देवि हृदयं मम मूलदेशः चापाधिरोपणविधौ चरणाञ्चलेन सम्भाव्यते किल समाक्रमणं कदाचित्। आस्ताय दारुणतरं कमपि स्वभावम्। अत्यन्तदुष्कृतकृतामपि शिक्षणाय गृह्णासि सायकपदे कुसुमान्यमूनि मातः सुतेषु महती किल रूक्षतेयम्। पाशं शृणिञ्च करयोस्तव भावयन्तः संस्तम्भयन्ति वशयन्ति च सर्वलोकान्। चापं शरञ्च सकृदम्ब तव स्मरन्तो भूपालतां दधति भोगपथावतीर्णाः। पाशाङ्कुशौ तव करे परिचिन्त्य राग द्वेषौ जयन्ति परमार्थविदस्तु धन्याः। एकत्र चापमितरत्र शरञ्च मत्वा व्यावर्तयन्ति हृदयं विषयान्धकूपात्। उत्क्रान्तमान्तरमिदं करणं जनानाम् अप्येति चन्द्रमिति हि श्रुतयो वदन्ति। आस्तामिदं मम तु देवि मनोऽधुनैव लीनं दृढं वदन चन्द्रमसि त्वदीये। विद्यात्मनो जननि तावकदन्तपङ्क्तेः वैमल्यमीदृगिति वर्णयितुं क्षमः कः। तत्सम्भवायदमला वचसां सवित्री तन्मूलकं कवियशोऽपि ततस्तरां यत्। स्वच्छापि ते वहति यत्किल दन्तपङ्क्तिः स्वच्छन्दनिर्दलितदाडिमबीजशोभाम् तन्मे रजो व्यतिकराधिकपाटलिम्नि चित्ते परं परिचयादिति चिन्तयामि। अर्धं जितत्रिपुरमम्ब तव स्मितं चेत् अर्धान्तरेण च तथा भवितव्यमेव। तच्चिन्तये जननि कारणसूक्ष्मरूप स्थूलात्मक त्रिपुरशान्तिकृते स्मितं ते। मत्क्लेशदर्शनपरिद्रवदन्तरङ्ग हैयङ्गवीनपरिवाहनिभं जनन्याः अन्तस्तमोपहमनुस्मरतां जनानां मन्दस्मितं भुवनमङ्गलमस्तु भूत्यै। सांसिद्धिकाननसरोरुह दिव्यगन्ध सान्द्रीकृतेन्दुशकलाकलिताधिवासम् ताम्बूलसारमखिलागमबोधसारं मातर्विधेहि मम वक्त्रकलाचिकायाम्। नासामणिस्तव शिवे चिरसंस्तवेन प्रत्याहृते मनसि भाति तपोधनानाम् अज्ञानसन्ततिनिशात्ययसूचनार्थम् आविर्भवन्त्यसुरदेशिकतारकेव। ताम्बूलगर्भपरिफुल्लकपोललक्ष्य ताटङ्कमौक्तिकमणि प्रतिबिम्बदम्भात् हस्तद्वयव्यतिकरामलसत्त्वमाद्यं वर्णं बिभर्ति जठरे तव वक्त्रबिम्बम्। दत्ते श्रियं बहुविधां कुशलानि दत्ते दत्ते पदं सुरपतेरपि लीलयैव। ईदृग्विधाम्ब तव दृष्टिरितोऽधिका वा नाद्यापि कर्णमतिवर्तितुमीश्वरीयम्। पाषाणकूटकठिने जनदुर्विगाहे व्यर्थं महत्युपनिषद्विपिने प्रवृत्ता सेव्येत केन तव लोचनचन्द्रिकेयम् येनां निपातय सकृन्मयि तप्यमाने। कामं शिवेन शमितं पुनरुज्जगार दृष्टिस्तवेति किमियं जननि स्तुतिस्ते। लीलाप्रसूतपुरुषार्थचतुष्टयायाः तस्याः परन्तु स भवत्यवयुत्यवादः। सोमो जगज्जनयितेति यदाह वेदो नेदं लता परमिति भ्रमितव्यमार्यैः। यशैव वामतनुवर्ति भवदृगात्मा चन्द्रो जगत्सृजति तत्पर एष वादः। सूच्यग्रवद्वसुमतीमणुवच्च मेरुं दृष्टिर्यदम्ब तव पश्यति दानशौण्डा। दृष्टास्त्वया वयमपीह ततः स्मरामो वेशन्तमेव भवसागरमुत्तरङ्गम्। वाणीनिकेतनतया घनसारगौराः कल्हारकेसररुचः कमलानुषङ्गात् मातर्जयन्ति शरणागतलोकचेतो मालिन्यमार्जनवशादसिता कटाक्षाः। आकर्णमुल्लसति मातरपाङ्गदेशे कालाञ्जनेन घटिता तव भाति रेखा शैवालपङ्क्तिरिव सन्तत निर्जिहान कारुण्यपूरपदवी कलितानुबन्धा। विश्वं सृजत्यवति हन्ति च यः कटाक्षो विश्वस्य तां कथमसौ चपलस्वभावः। एषोऽपि यामनुसरल्लभते यशांसि तामेव विश्वसिमि देवि तवानुकम्पाम्। अर्धं कलङ्करहिता करुणैव शम्भोः अर्धं गुणास्तदितरे सकला समेताः। इत्यम्ब सम्प्रति किल स्फुरितं रहस्यं सम्पश्यतो मम भवन्मयमैषमर्धम्। अम्ब भ्रुवोस्तव विचेष्टितमप्रमत्तं सम्पश्यतां निज निजार्थनिदेशहेतोः। तन्मूलदेशनिहितानि भृतासुराणां दृष्टिः प्रयाति मृगणाभिविशेषकत्वम्। सारं कणं कणमघर्मरुचां सहस्रात् सङ्गृह्य निर्मितमिदं तव वक्त्रबिम्बम्। तावत् सुधाकरकलङ्ककुलानि पश्चात् अन्यत्र देवि निहितानि कचापदेशात्। विन्यस्तमिन्द्रमणिकन्दलसुन्दरेषु केशेषु ते स्फटिकनिर्मलमिन्दुखण्डम्। आधारसङ्गतिवशादसितायमानम् इन्दीवरच्छदवतं सदशां बिभर्ति। चिन्तामणिस्त्रिभुवनेश्वरि कौस्तुभश्च ख्यातौ मणि तव गृहाङ्गणकुट्टिमस्थौ। किं रत्नमन्यदुपलभ्य किरीटकोटिं वाचस्पति प्रभृतयस्तव वर्णयन्तु। प्रादुर्भवत्तरणिबिम्बशतारुणानि पर्याप्तशीतकिरणायुतशीतलानि शृङ्गारसारपरिवाहमयानि मातः अङ्गानि केऽपि चरमे जनुषि स्मरन्ति। प्रत्यग्रकुङ्कुमरसा कलिताङ्गरागं प्रत्यङ्गदत्तमणिभूषणजालरम्यं ताम्बूलपूरितमुखं तरुणेन्दुचूडं सर्वारुणं किमपि वस्तु ममाविरस्तु। अर्धं स्त्रियस्त्रिभुवने सचराचरेऽस्मिन् अर्धं पुमांस इति दर्शयितुं भवत्या। स्त्रीपुंसलक्षणमिदं वपुरादृतं यत् तेनासि देवि विदिता त्रिजगच्छरीरा। निर्मासि संहरसि निर्वहसि त्रिलोकीं वृत्तान्तमेतमपि वेत्ति न वा महेशः। तस्येश्वरस्य गिरिजे तव साहचर्यात् जातश्रुतेष्वपि जगज्जनकत्ववादः। सत्तास्य खण्डसुखसंविदसि त्रिलोकी सर्गस्थिति प्रतिहतेष्वपि निर्व्यपेक्षा। त्वामन्तरेण शिव इत्यवशिष्यते किम् अर्धं शिवस्य भवतीत्यनभिज्ञवादः। नास्मिन् रविस्तपति नात्र विवाति वातो नास्य प्रवृत्तिमपि वेद जगत्समस्तम्। अन्तःपुरं तदिदमीदृशमन्तकारेः अस्मादृशास्तु सुखमत्र चरन्ति बालाः। त्वत्सन्निधानरहितो मम मास्तु देशः, त्वत्तत्त्वबोधरहिता मम मास्तु विद्या, त्वत्पादभक्तिरहितो मम मास्तु वंशः, त्वच्चिन्तया विरहितं मम मास्तु चायुः। त्वं देवि यादृगसि तादृगसि त्वमीदृक्, एवेति वक्तुमपि बोद्धुमपि क्षमः कः। मामेव तावदविदन्नति पामरोऽहम्, मातस्तुतिं त्वयि समर्पयितुं विलज्जे। काचित् कृता कृतिरिति त्वयि सार्पितेति, कापि प्रमोदकणिका न ममान्तरङ्गे। मौढ्यं मदीयमिह यद्विदितं ममैव, किं त्वं भविष्वसिमि दीनशरण्यतां ते। कालानपास्य विषुवायन सङ्क्रमादीन् अस्तङ्गते हिमकरे च दिवाकरे च, अम्ब स्मरेयमपि ते चरणारविन्दम्, आनन्दलक्षणमपास्तसमस्तभेदम्। चतुरध्यायी रूपम् कलहंसव्यञ्जनं जगन्मातुः अपरब्रह्ममयम् वपुरन्तः शशिखण्डमण्डनमुपासे। चतुरध्यायी रूपम् कलहंसव्यञ्जनं जगन्मातुः अपरब्रह्ममयम् वपुरन्तः शशिखण्डमण्डनमुपासे। इति श्रीनीलकण्ठदीक्षितविरचित श्री आनन्दसागरस्तवं सम्पूर्णम्।